सीताया यानि दैवासन्नाकृते स्थानि सर्वशः भूषणानि त्रिधा भूत्वा तान्येव संसदैव च अथ चूडामणिं दिव्यं दातुं रामाय सादरौ यद्यप्येतन्न पश्यन्ति निशाचरगणास्तु ते त्रिलोकचारिणः सर्वे पश्यन्तु ऋषय एव च तेषां विडम्बनायैव दैत्यानां वञ्चनाय च पश्यतां कलिमुख्यानां विडम्बोऽयं कृतो भवेत् कृत्वा कार्यमिदं सर्वं विशङ्कः पवनात्मजः आत्माविष्करणे चित्तं चक्रे मतिमतां वरः अथ वनमखिलं तद्रावणस्यावलुम्प्य चिद्रुहमिममेकं वर्जयित्वा शुवीरः रजनिचरविनाशं काङ्क्षमाणोऽतिवेलं मुहुरतिरवनादीतोरणं चारुरोह अथा शृणोदशाननः कपीन्द्रचेष्टितं परं विदेश किङ्करान् बहून् कपिर्निगृह्यतामिति समस्तशो विमृत्यवो वराद्धरस्य किङ्कराः समासदन् महाबलं सुरान्तरात्मनोऽङ्गजम् अशीतिकोटियोधपं पुरः सराष्ट्रकायुतम् अनेक